शाङ्करीतनूजाय शाश्वताय मङ्गलम् शङ्कराय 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 मङ्गलम् शाङ्करीतनूजाय शाश्वताय मङ्गलम् गुरुवराय मङ्गलम् दत्तात्रेय मङ्गलम् राजराम मङ्गलम् रामकृष्ण मङ्गलम् अय्यप्प मङ्गलम् मणिकण्ठ मङ्गलम् शबरीश मङ्गलम् शास्त्राय मङ्गलम् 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 नित्यजय मङ्गलम् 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 नित्यशुभ मङ्गलम् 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 नित्यजय मङ्गलम् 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 नित्यशुभ मङ्गलम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् उमाकान्ताय कान्ताय कालिदासप्रदायिने श्रीगिरीशादेवाय मनुराधाय मङ्गलम् मङ्गलाशासनफलैः वदाचार्य पुरोगमैः सर्वैः सर्वैराचार्यैः सत्पुरायात्ममङ्गलम् வெற்றிவேல் முருகனுக்கு சந்தவேல் முருகனுக்கு வெற்றிவேல் முருகனுக்கு சக்திவேல் முருகனுக்கு శరణ భవని శరణమయ్యప్ప గణపతి సోదరణి శరణమయ్యప్ప నానావిధ పరిమళ మంగళ నీరాసనం దర్శయామి నమస్కరోమి